ओम गणानन्त्वा गणपतिं हवामहे प्रियानन्त्वा प्रियपतिं हवामहे निधेनन्त्वा निधिपतिं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा। ओम गं गणपतये नमः नमः। हवायामि स्थापयामि पूजयामि। ओम अम्बे अम्बिके अम्बालिके नमानयति कसन स्वसख्या स्वाकाः सुभद्रिकां काम्बीलवासिनीं। ओम अम्बायै नमः। अम्बाय आवायामि स्थापयामि पूजयामि। ओम जलकन्दः प्रथमं जायमाना उदन्तसुमिदा दुतदा पुरीखाता सेन सपक्षा हरिण बाहु उपस्तुत्यं महि जातं ते अर्वण्ण। ओम कार्तिकाय नमो नमः। आवायामि स्थापयामि पूजयामि। ओम अयं गोः पृश्निक्रमिदसदनं मातरं पुरा पितरं च प्रियं सवः। ओम श्री नंदीश्वराय नमः। नंदीश्वर आवायामि स्थापयामि पूजयामि। ओम असवे स्वाहा वसवे स्वाहा विभवे स्वाहा विश्वते स्वाहा गणश्रिये स्वाहा गणपतये स्वाहा विभवे स्वाहा धीपतये स्वाहा सुसाय स्वाहा सगुं सर्पाय स्वाहा चंद्राय स्वाहा ज्योतिषे स्वाहा मलिम लोचाय स्वाहा दिवपतये स्वाहा। ओम श्री कार्तिक मुखाय नमः। आवायामि स्थापयामि पूजयामि। ओम कुविदंगा यवमन्तो यवं चिदाता दान्तानुपूर्व वियो या इयैखे काम कृणुहि भोजनानि वर्किको नमः उक्तिं यजन्ति। ओम श्री कुबेराय नमः। कुबेराय आवायामि स्थापयामि पूजयामि। ओम भद्रं कर्णेर्वेः शृणुयाम देव भद्रं पश्येमा च विदधताः स्थिरैरङ्ग तुष्टुवागुं ससनोमि व्यसेमहि देवहितं यदायुः। ओम श्री वीरभद्राय नमः। वीरभद्रावायामि स्थापयामि पूजयामि। ओम नमो सुसर्वेभ्यो जे के च पृथिवीमनु ये अन्तरिक्षे ते दिवितेभ्यः सर्वेभ्यो नमः। श्री सर्पाय आवायामि स्थापयामि पूजयामि। ओम नमः संभवाय च मयो भवाय च नमः। शंकराय च महेश्वराय च नमः। शिवाय च शिवतराय च। ओम श्री साम सदाय नमः। शिवायं स्थापयामि पूजयामि। ध्याये ध्यानं समर्पयामि। ओम वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरा वन्दे वसूनां पतिं वन्दे सूर्यशशाङ्कवन्यनयनं वन्दे मुकुन्दप्रिया वन्दे भक्तजनाश्रयं च वरदां वन्दे शिवं शङ्करं। ध्याये ध्यानं समर्पयामि। मन्त्रपुष्पाञ्जलिं समर्पयामि। शिवाय नमः सूर्यपाराय नमः सिद्धाय नमः सुक्ताय नमः सवाहनाय नमः। ओम भूर्भुवस्सुवः सदा साम्ब सिद्धाय नमो नमः। तदुपरान्ते हस्तयोत्थाय देवानाम् आवाहनं कुर्यात्। ओम वाद्योर्वाद्यं अस्योर्घ्यं मुखे आचमनीयं सर्वाङ्गे स्नानं समर्पयामि। ओम भूर्भुवस्सुवः सदा साम्ब शिवाय नमः सपरिवाराय नमः सिद्धाय नमः सुक्ताय नमः सवाहनाय नमः। ओम भूर्भुवस्सुवः सदा साम्ब शिवाय नमः। ओम भयः पृथिव्यां भय ओकरे पयो दिव्यन्तरिक्षे पयो दाः बृहस्पतिः प्रदिशाः सन्तु मजम्। ओम भयः पृथिव्यां भय ओकरे
कपायो दिव्यान्तरिक्षे पयोदाः पयस्वती प्रादिशाः सान्दोमजयम्मा पयस्नानं समर्पयामि पयस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्त आश्विनः श्वेतः श्वेताक्षो ऋणसे रुद्राय पशुपतये करणाय मा अपलिप्त्वा रौद्रा नमो रूपाः पार्जन्याः ततुप्रान्ते कृतस्नानं समर्पयामि ॐ त्रितं मेमेक्षे त्रिताधिग्रामानो आकारिकां जिष्णोरवस्य वाजिनः सुरधीनो मुखाकारत्प्राण आयुगं सीतारिखता ॐ दधिस्नानं समर्पयामि दधिस्नानं ते पुनः धृतस्नानं समर्पयामि ॐ धृतं मेमेक्षे धृतमस्य यो निधृते धृतो श्रितादितो दितमस्य धाम अनुस्वधाम वहमादाय स्वाहा कृतं ऋकं वक्षि अभ्यं धृतस्नानं समर्पयामि धृतस्नानं ते पुनः शुद्धदक्षिणानं समर्पयामि ॐ देवस्त्वा सवितो प्रसवेशिनो बाहुभ्यां पुष्णो हस्ताभ्यां शुद्धदस्नानं समर्पयामि शुद्धदस्नानं ते पुनः मधुस्नानं समर्पयामि ॐ मधुवातारिताय ते मधुचरन्ते सिन्धवः मार्देर्नः सन्तो कविः मधुनक्तमुक्तो कशो मधुमत्पार्थिवगुं राजा मधुद्योरसुनः पिता मधुमानो वनस्पति मधुर्मा असुसूर्धः मादेर्गावो भवन्तु नः मधुवातास्नानं समर्पयामि मधुस्नानं ते पुनः शुद्धदस्नानं समर्पयामि हरे सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते शर्करास्नानं समर्पयामि ॐ अपागुं रसमुदय सागुं सूर्ये सन्तागुं समाहितं अपागुं रसस्य यो रसतं भोगृहाणं युतं मुपयामा गृहीतोऽसीन्द्रायत्वा जुष्टं गृहाणामेखते योनिरिन्द्रायत्वा जुष्टतमम् ॐ श्री भगवते श्याम सदाशिवाय नमः सर्गास्नानं समर्पयामि सर्गरास्नानं ते पुनः शुद्धदक्षिणानं समर्पयामि ॐ देवस्त्वा सवितुः प्रसवे स्वेनो बाहुभ्यां पुष्णो हस्ताभ्यां शुद्धोदस्नानं समर्पयामि शुद्धोदस्नानं ते पुनः गन्धोदस्नानं समर्पयामि ॐ गन्धद्वारं दुरादशां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियाम् गन्धोदक्षिणानं समर्पयामि गन्धोदक्षिणानं ते पुनः शुद्धोदक्षिणानं समर्पयामि ॐ शुद्धबालः सर्वशुद्धबालो बडबालकाशिनः श्वेतः श्वेताक्षोरुणसे रुद्राय पशुपतये करणाय महाबलत्वा रौद्रा नमो रूपाः उपार्जन्याः ततोप्रान्ते पञ्चामृतस्नानं समर्पयामि ॐ पञ्चनद्याः सरस्वतीमपि यन्त्रिसतो सदा सरस्वती तु पञ्चदासो देशे भवसरिता ॐ पञ्चामृतस्नानं समर्पयामि पञ्चामृतस्नानं ते पुनः शुद्धोदकस्नानं समर्पयामि ॐ देवस्त्वा सवितुः वृषभेषु बाहुभ्यां पुष्णो हस्ताभ्यां ततोप्रान्ते पुनः सुगन्धितैलं समर्पयामि
ॐ तं त्र्यम्बकं यजामहे सुगन्धे पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ श्रीभक्ते साम सदाशिवाय नमः सुगन्धितैलस्नानं समर्पय सुगन्धितैलान्ते पुनः शुद्धदक्षिणानं समर्पयामि ॐ देवस्ता सवितुः प्रसवेशिनो वाचां पुष्णो हस्ताभ्यां मा ओम ततुप्रान्ते ओम देवस्त्वा सवितुः प्रसवेशिनो बाहुभ्यां पुष्णो हस्ताभ्यां मा ततुप्रान्ते ऊर्ध्वतस्नानं समर्पयामि ओम अगं सनाते अगं सोः प्रचतां परुखा परु कन्दस्ते सोममदायुरशो अच्युताः श्री भगवते शाम सदाशिवाय नमः ऊर्ध्वस्नानं समर्पयामि ऊर्ध्वस्नानन्ते नमः पुनः शुद्धोदक्षिणानं समर्पयामि ओम शुद्धबालाः सर्वशुद्धबालो मणिबालस्ताश्विनाः शेताः श्वेताक्षो रुणसे रुद्राय पशुपतये करणाय मा अपलित्वा रौद्रा नमो रूपापर्जन्याः गंगा गोदावरी रेवा पयोष्णी यमुना तथा सरस्वती तीर्थजातं च स्नानार्थं प्रतिगृह्यताम् पुष्कराद्यानि तीर्थानि गंगाद्या प्रतिगृह्यता आयन्तु मम रक्षार्थं स्नानार्थं प्रतिगृह्यताम् ओम श्री भगवते श्याम सदाशिवाय नमः शुद्धोदक्षिणानं समर्पयामि शुद्धोदक्षिणानन्ते पुनः आचमनीयं जलं समर्पयामि तो पुरांते षडन्यास आप हाथ जोड़ लीजिए ओम मनो ज्योतिर्जुकदा माजस्य बृहस्पते जज्ञामिमन्धनु जज्ञगुं समिमन्धनातो विश्वे देवासयम दयन्तार्मो प्रतिष्ठा ओम हृदयाय नमः समिधा जनानां प्रतिधेनुमिवायति मुखा सम्मा जपा इव प्रवया मुजिहान प्रभा नमः सृस्तेनाकमच्छा ओम श्रीशे स्वाहा ओम ऊर्धानन्देवो अर्थिं पृथिं वैश्वानरमित आजातमग्निं मा कविगुं सम्राजमतिथ जनानां मा सन्ना पात्रं जनयन्त देव एकः ओम शिखाय वकट ओम वर्माणि देवर्मणा छादयामि सोमस्त्वाराजामृतेनानुवस्तां मा उरोर्वरीयो वरुणसे किणोतु जयन्तन्त्वानुदेवा वदन्तु तच्छुरुता विश्वतो मुखो विश्वतो बाहुरुता विश्वतस्वाता सम्बाहुभ्यां धमति सम्पदत्रेध्या भूमि जनयन् देव एकः मानस्तोके तनये मान आयुके मानो गोकमान अश्वे खुरेरिकः मानो वि रुद्रभाविनो वदे रविकमन्दः सदमित्वा हवामहे ओम अस्त्राय फट ओम ध्याये नित्यं महेशं रजतगिरिनिभं चारुचान्द्रावतंसं रत्नाकल्पो जलाङ्गं परशुनिगभरा वेतिहास्तं प्रसन्नं पदमासीनं समन्तां स्तुतमम गणैर्व्याधकृतिं वसानां स्वाजं विश्ववन्द्यं निखिलवयरं पंचवक्त्रं तनेत्रं ध्याये ध्यानं समर्पयामि शिवाय नमः सूर्यभाराय नमः सिद्धाय नमः सक्ताय नमः सवाहनाय नमः ओम भूर्भुवस्सुवः दासां शिवाय नमः नमः अमृता पहले अमृता ना 16 मंत्र दिया दूध
हरिः ॐ मा ॐ भू ॐ भुवा ॐ स्वा ॐ नमस्ते रुद्राण्यवहुतो दैकमे नमः बाहुव्यामुदते नमः जाते रुद्रशिव तरुणघोरा पापकाशिनी तया न स्तन्वासन्तमया गिरिसन्त विचाकसी जामिकुं गिरिसन्तस्ते बिभ्यर्कस्तवे शिवाङ्गिरित्रतां कुर्माहि गुंसि पुरकं जगता शिवेन नव च सात्वा गिरिसाक्षा वदामसि जतानः सर्वाणि जगदयक्ष्मगुं सुमन असता अद्य वोचादादिवक्ता प्रथमो देव्यो विशक अयेच्च सर्वाञ्जां भायन्त सर्वाश्च जातु धान्यो धराचेः परासुव असो जस्ताम्रो अरुण उत बभ्रुः सुमङ्गल जय चेनागुं रुद्रा अवितो दुःखश्रिताः सहस्रशो वैखा गुं एड एमहि असो जो वसपति नीलग्रीवो विलोहिता उतेनं गोपा अदृशन्नुजहाजः सदिष्टो मिडयातिना नमोस्तु नीलग्रीवाय सहस्राक्षाय मीडोगे अतोगे अस्य चत्वानो हन्तेभ्यो करन् नमः प्रमुञ्च धन्वनस्तोमवयो रात्र्योच्चाम् जात्सते हस्तैकवः पराता भगवौ अपाभ्य विजन्धनो कपर्दिनो विसल्लो वाणवा उत अने सन्न सजाइकव अभुरसनिकङ्गदे जाते हेतुर्मि दुष्टमहस्ते भवोवते धनो दयास्मान् लक्ष्ममयस्मया परिभुजा परिते धन्वनो हेतिरस्मान् विणतु विश्वतः अतो जाइकदिस्तवारे अस्मन्निदेहितम् अवतत्य धनुष्वं शास्त्रा च सते खदे निषेज संज्ञान मुखा शिवो नः सुमना भवा नमस्त आयुधाय नातताय कृष्णवे उभाभ्याम् उत ते नमो बाहुभ्य तव धन्वनो मानो महान्तमुतमानो अर्वकामानो छन्दमुतमानो चितम् मानो वरेः पितमं मोतमातरम् प्रियास्तन्वो रुद्ररीरिकाः मानस्तोके तनये मान आयुके मानो गोकुमानो वसैकुरीरिकः मानो वीरा रुद्रवामिनो वदीरविवन्तः सदविद्वाहवामहे ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृताः से स्नान करवाइए। ॐ शुद्धबालः सर्वशुद्धबालो मनबालस्तः श्रीनः श्वेतः श्वेताचूर्णस्ते रुद्राय पशुपतये कर्णाय अपलितो रौद्रा नमो रूपा पर्जन्या ॐ शुद्धस्नानं समर्पयामि ओम भूर्भुवस्वः साम्ब शिवाय नमः सपरिवाराय नमः सिद्धाय नमः शक्ताय नमः ओम भूर्भुवस्वः साम्ब शिवाय नमः पादोधाय ध्यानं समर्पयामि वन्दे देवोमापतिं सुरगुरो वन्दे जगत्कारणं वन्दे
पन्नगभूषणं दिगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवर्णनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। जय ध्यान समर्पयामि मंत्रपुष्पाञ्जलि समर्पयामि। साम्ब शिवाय नमः सपरिवाराय नमः सिद्धाय नमः शक्ताय नमः समाहनाय नमः। ॐ भूर्भुवः सदा साम्ब शिवाय नमः। ॐ गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधेनां त्वा निधिपतिं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा गायत्रे तुषो जगत्यानि चुपान्त्या प्रियतुष्णिहा ककुशोचिभिः साम्यन्दुत्वा सास्तोमा सचुन्दरावृतः सप्रमाणिकया सप्तदेव्याः पूर्वे काम्बन्तः मनुदर्शदेरा अन्वाले वीरेरथो नरस्मिन्ना जजाग्रतो दूरमुदैति दैवं ददु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिगं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण पशो महि किणो जगे कृणवन्ति विदते कुदेरा जगपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो दिति च ज्योतिरन्तर्मितं तस्मान्नारीते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमेतं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं तेन जगसायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु जस्मिन् प्रतिशिदारतना भाविवाराः जस्मै चितं सर्वमोदं प्रजानां तन्मे मनः तिरस्मानि वजन्मनुख्यान्नेनीयते भेषुभिर्वाचिन इवाहित प्रतिष्ठिरञ्जविषं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीरे पुरुषः सहस्राक्षः भूमिगुं सर्वतस्मिन् प्रतिष्ठदशाङ्गुलमावरुकः वेदगुं सर्वं जद्भूतं न च भाव्यं मा उतामितं शेषानो जदन्नेन तिरोहदे एतावा च महिमातो जाय च पुरुषः बाधो निद्रपादस्यामि तन्ते कृपादूर्ध्व उदयत्पुरुषः पादो क्षया भवद्गुणः ततो पञ्चरामस्य वेदतो विराडजायत विराजो अधिपूर्वः सदातो अचारि च तपस्यात् भूमिमतो पुरः तस्मात् ज्ञात् सर्वहुतः संगदा जन्म पशुता चक्रे वाय नारण्यागाम्या च दे तस्मात् ज्ञात् सर्वहुतारि च सामानि जगिरे छन्दा गुंसि जगिरे तस्मात् तस्मात् अजायत तस्मात् अजायन्त ते केचो भयानतः गावो जगिरे तस्मात् जाता अजावया तं जग्यमर प्रोक्षन्मरुकञ्जातमरत् तेन देवा अयजन्त साध्यारिखय च दे जद्वृकं तो कतिदाव्यकल्पयन्न मुखाङ्किमस्यासेत् किं हो किमोरो बाधा उचेते ब्राह्मणो समुखपात् बाहुराजन्नः कृता भजामो सूत्रो अजायता चन्द्रमा मनसो जातकक्षो सौर्धो जायता श्रोत्रादाय च प्राणजम् समवर्तता पद्व्यामो विरतः श्रोत्रादता लोका कल्पयन् तत्पुरुषे देवा जगमतन्वत वसन्तो सासीदाग्रेस्मैतमः शरदवेः सप्तासा संवरितश्रीः सप्तसमिदाः कृता देवा जगजन्तन्वाना अवदनन् पुरुषं वचोम्मा जज्ञेन जगमयजन्त देवास्तानि धर्माणि प्रथमान्यानन्दा हे अनागं महिमानः सदन्तप्रभुर्वे साध्याः स्वकर्मणः समवर्तता
पश्यति वर्तमाजानमगरे वेदामेकां मुरुगां वहन्तमादित्यवर्णं तमसा परस्ताता तमेवावितत्वात्युमित्यमेति नान्या ता विद्यते यन प्रजापतिश्चरति गर्भै अन्तर्जायमानो बहुधा विदाय देवजगदौनमरिवचन्दनेरातस्मिन्नतसुरभुवनानि विश्वो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वोचो देवेभ्यो रुचां ब्राह्मण जनयन्तो देव अग्रे तदब्रुवन्नाजस्तेव ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्चते लक्ष्मी शौम्यं अहोरात्रे वाजयेनगराणिरोपमस्मिनो व्याप्तन्माय कृष्णनिखाणमों मयिखाण सर्वलोकामयिखाण हरि ओम आसो शिशानो मृगवो न भीम गणा गणः च वर्णचर्यमा संक्रन्दनो निमिकवीरः सदगुंसेन अजसकमिन्द्रः संक्रन्दनेन निमिखेन चुत्कारेण दुचवणेन दुषुणा तदिन्द्रेण जयत चाद्वं जुदो नरैकुहस्तेन विष्णा सैकुहस्तैः शनिकञ्जरिर्वसे सगं शिष्टा सायुधैन्द्रो गणेन सगं शिष्टा चित्सोमपापा ग्रधन्वा प्रतिहिता विरसात् बृहस्पते परिधिया मित्रा अपवादमानं प्रवञ्जन् सेना प्रमिणो जुदानयस्माकमितारथानां मामलविज्ञाय स्थविरा प्रवीराः सहजान्वाजी सामान ग्रह अविवीर अभिसत्वासहो जैत्रमिन्दरतमादिष्टगोविता गोत्र गोविदं वज्रबाहुं जयन्तमजमा प्रमितमोजसा इमगुं सजात वीरयध्वमिन्द्रगुं सखाय अनुसगुं रवध्वं मा अभिगोत्राणि सहस गाहमानोदयो वीरः सतमिन्दुरिन्द्र जवनः मृतना खडयदोस्माकगुं न अवसु प्रेषु इन्द्र आसान्येता बृहस्पति न जज्ञः पुर एतु सोमाः देवतीनामभिभञ्जतीनां जयन्तीर्मरुतो जन्तौ ब्रह्मा इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मारुतसं महामनसा भुवन चवानां गोको देवान् जयतामुदसात् उद्वित्राहन् वाजिनां दुरथानां जयता जन्तु अस्माकमिन्द्रः संविते खुद्वजे ग्रहणाङ्गानपे परेहि अविप्रेहि निर्दायसु शोकैन मित्रातम सचन्तामा अवशिष्टा परापतत् जयता नर इन्द्रो वः सर्म जक्षतो विश्वाः सर्म असोजासेना मरुतः परेकामपेति न ओजसा स्वर्धमानात अततमतसा प्रवृतेन दतामि अन्यो अन्यन्न जानना मारानिसिका इव तन्न इन्द्रो विस्मतिरदितिः सर्वजगतो विश्वा सर्वजगतो मरमाणि ते वरमणाच्छादयामि सोम राजामृतेनानुवस्तामरोर्वर्यो वरुणते कृणोत् तन्त्वानुदेवा मदन्तु हरिः ओं मा ब्राड्भिहत्यवतु सौम्यं मध्वायि ददद कपिवृदा विराजते उद्यतञ्जात वेदसन्देवं महान्तिके तवः दिशेवसाय सूर्यं माजेना भवगजत पुरण्यन्दञ्जना अनुतं वरुणवसते देव्या वर्धसो आगता गुणथेन चोर्जत मध्वा जगन् आदितं प्रग्नदायं मेन यतं प्रग्नदायं मेन चित्रं विजनन्दो हसे ध्वनिमा सञ्जयन्तमनुयासु वर्धसे अयं मेन चोदयत् श्रीगर्भ ज्योतिजरायुरजसो विमान इमपपगुं सङ्गमे सूर्यजसि सुन्नमिभ्रामति वीर्यहन्ति चित्रं देवानामुदगादनेक चतुर्मत्रस्यावर्णसग्नेः आप्राध्या पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतु आन इडा विरुदते सुजसे विश्वानरः सविता देव
अपि जता जुवानो मसथानो विश्वं जगति विद्वेगमनीक जदद्यक च वित्रान्नुदगा अविसूर्जन् सर्वं ददित् एवसे तर्वणि विसदो जोजगृतसामाभिरोसनम् अस्तो यदेव तन्मैत्यं मध्याकटो विततपुं सञ्जपारा जगेर्विदा सतत्राद्राद्रा देवानुते सतमन्नेत्रे तन्मरुतवं सूर्योरूपं किणुदेज्योरुपस्थे अनन्तमुनदस्य पादः कृष्णमन्नधरिता संवर वणमः असे सूर्यवर्धुत्यमः असे महस्तो सतिभाम पानस्य ते द्वादेवमः असे वट्सूर्यस्रवमः सत्रादेवमः असे मन्ना देवानां पुरोहितो विभुज्योतिरदाभ्यम् आश्रायन्त इव सूर्यन् विसेदिन्दज जनमानसो जसा प्रतिभागन्नदीदिमा अद्यदेवा उदिता सूर्यसन् गुसः प्रवृता निरवद्याता तन्नो मितो वर्णो मान्तमदिते सुन्धो पृथिवी उतद्योः आदिश्रेण रजसात्मानो निवेदन्नमिदं मिदं चायरण्येन सवितार्तेन देवो याति पुराणि प्रसन्ना हरे ओम ओम भू ओम भुवा ओम स्वा ओम नमस्ते रुद्रं न बहुतो दैकवे नमः व्यापतये नमः जाते रुद्रशिवा तनूरघोर पापगास तया न तन्वासन्तमया गिरिसन्ता विचाकसि जामिकुं गिरिसन्तास्ते विवकस्तवे शिवाङ्गिरि तथा कुरुमाय चेहि निवर्तयाम्यायुखे जतानाः सर्वामि जाता यक्ष्माकं सोमाना अद्यवो जदधिवक्ता व्रतमो धान्यो धराचिः परासुवा असोजस्ताम् अरुणौ तव बभ्रुः सुमङ्गलः जयचेन रुद्रा अवितो दिक्षुजताः सहस्रशो वैकागुं नहि मयि असोजो वसुपतिनीलग्रीवो विलोहिता उतेनङ्गोपादिशन्नदिसन्नुजः सतिष्ठो मिडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय अतो जयसत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्मनसुमुभयो राज्ञो जाम्मा जासते हस्तैकवा पराता भगवो बपा विजन्दनो कवसमुरन्निकङ्गनिः जाते हेतुर्मे दुष्टमास्ते भगवति धनो दक्ष्मया परिभुजा परिते धन्वन् हे धीरस्वान् विणोतु विश्वतः तो जैकति सवारे अस्मन्निः कम्मा अवदत धनुष्टकुङ्गास्रसते कुदे निसर्जसल्ल मुखा शिवो नः सुमना भवा नमसा आयुधाय नातत् तृणवे उभाभ्याम तते नमो बाहुभ्यां नवधन्वने मानो मान्दमुदमानो अर्वकं मानो छन्दमुदमान चिदम्मा मानो वदेहे पितरं मोतरं मानः प्रियतन्वो रुद्ररेरिकः मानतो केतन हे मान आयुष्मानो भोगमानो स्वीवरेरिकः मानो वीरानुग्रविनो वधेरविवन्ता सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान् निशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमो साय व्याधिने नानां पतये नमो नमो भवस्य हित्यै जगतां पतये नमो नमो रुद्राय तथायिने चित्राणां पतये नमो ताया हन्त्यै वनानां पतये नमो नमो रोहितास्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्किता यौखदीनां पतये नमो मन्त्रिणे वायक्षाणां पतये नमो नौचे गोघाय तन्त्रदीपतीनां पतये नमो कृष्णाय दादावते सुवानां पतये नमो नमः सहमानाय निव्याधिनि आप्याधिनीनां पतये नमो नमः आप्याधिनीनां पतये नमो नमो निकङ्गिने ककुभाय स्तेनान् पतये नमो नमो निचेर विपरिचराय रण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायुनां पतये नमो निकङ्गिने दिगुणैत्राणां पतये नमो शिकायभ्यो जगंसद्भ्यो मुषडातां पतये नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमो स्नेकिने गिरिचराय कुलुञ्चानां पतये नमो नमो युग्मद्भ्यो धन्वाय चवो नमो नमः आतन्मानेभ्यः प्रतिददानेभ्यः च नमो नमो आयच्छद्भ्यो शतभ्यः चवो नमो नमो विशुद्भ्यो विद्यद्भ्यः चवो नमो नमो जागरवच्चवो नमो नयासयानेभ्यः आशिरेव चवो नमो नमो नमः चितभ्यो नमो नमः तिष्ठद्भ्यो ध्यावद्भ्यः चवो नमो नमः सभाभ्यः सभापतिभ्यः चवो नमो नमो सेभ्यो सपतिभ्यः नमो नमः आभ्यादिनेभ्यो विविदन्तिभ्यः चवो नमो गणभ्यस्त्रीगुंहदेभ्यः चवो नमो नमो गणेभ्यो गणपतिभ्यः चवो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यः चवो नमो कृतसेभ्यो कृतपतिभ्यः चवो नमो नमो विरूपेभ्यो विस्वरूपेभ्यः चवो नमो नमः सेनाभ्यः सेनानिभ्यः चवो नमो नमो रथेभ्यो रथेभ्यः चवो नमो नमः छत्रिभ्यः सङ्ग्रहीभ्यः चवो नमो नमः अर्वेभ्यः चवो नमो नमः
नाम चतुर्योरतकारे गच्छवो नमो नमः कुलालेभ्यः कर्मणेभ्यः च वो नमो नमः निषादेभ्यः पुञ्जिष्टेभ्यः च वो नमो नमः स्वानिभ्यो मृगायुभ्यः च वो नमो नमः स्वभ्यः स्वपतिभ्यः च नमो नमो चरुद्राय च नमः चाय सतधन्वने च नमो गिरिशाय शिवविष्टाय च मिदुष्टमाय चेकुम नमो च हर्ष्वाय च वामनाय च नमो नमो वृद्धाय च वृद्धये च नमज्ञाय च प्रथमाय च न आसवे नमः आसवे च जिराय च नमः शिव्याय च शिव्याय च नमः ऊर्म्याय च वसन्नाय च नमो नादेयाय च दिव्याय च नमः नमो ज्येष्ठाय च कनिष्ठाय च पूर्वजाय च परजाय च ओम नमः प्रगल्भाय च जगन्याय च नमः भूत्न्याय च सौम्याय च प्रतिसर्जाय च नमः सौम्याय च चाम्याय च नमः श्लोकाय च वसन्याय च नमः उर्वजाय च खल्याय च नमः वाण्याय च कक्षाय च नमः श्रवाय च प्रतिस्रवाय च नमः आसुखेनाय सुरता सुराय च अवभेदिने च नमो विल्मिने च कवचिने च नमो वर्गिणे च वरुतेने सुताय च सुसन्ध्याय धुन्दुभ्याय च हनन्याय च नमो विष्णवे प्रमिखाय च नमो निखङ्गिने चेकुमते तनमे तीक्षण वेचायुधिने च नमः स्वायुधाय च सन्धु सुधन्वने च नमः नमः श्रोत्याय च प्रपत्याय च नमो काट्याय च नित्याय च महाकुल्याय च चरस्याय च नमो नादेयाय च वैशन्ताय च नमः कुप्याय नमः कुप्याय च वाट्याय च नमो मेदित्याय च ताप्याय च नमो मेघ्याय च विद्याय च नमो वार्ख्याय च नमः नमो वात्याय ऋग्माय च वासव्याय च वासुपाय च सोमाय च रुद्राय ताम्राय च अरुणाय च संगवे च पशुपते च उग्राय भीमाय च नमो ग्रीवदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे नमस्त्राय नमः संभवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च प्रतरणाय चोतरणाय च नमस्तिथ्याय च नमः कुल्याय च नमः सस्प्याय च फेन्याय च नमः सेद्याय च प्रवज्याय च नमः किगुंशिलाय च क्षणाय च नमः कपर्दिने च पुलस्ताय च नमः हिरण्याय च प्रपथ्याय च नमो वाज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेज्याय च नमो हृदयाय निवेद्याय नमो काट्याय गविष्ठ्याय नमः सोक्त्याय नमः सोक्त्याय हरित्याय च नमः पागुंसभ्याय च चरस्याय च लोप्याय च लोप्याय च नमः उर्व्याय च नमः सूर्व्याय च नमः पर्णाय च पर्णदशाय च उद्गुरुमाणाय च विघ्नते च नमः आकिदते च प्रकिदते च नमः एकोकृतभ्यो धानुष्कदकृभ्यो नमो नमो वाकिरिकेभ्यो देवानासुं हृदयेभ्यो नमो विचलितेभ्यो नमो विचलितेभ्यो अनिर्हितेभ्यः द्रापे अंधससति द्रापे अंधसस्पते दरिद्रा नीललोहिता आसाम्प्रदानामेकां वसोना हेमरङ्गोचनः किञ्चन ममत इमरुद्राय तवसि कपर्दिना छदिराः यपरामहिमति यतासं सद्विपदे चतुष्पदे विश्वसङ्ग्रामे आत्मन्ननातुरं जाते रुद्र शिव तनोः शिवाय स्वभिगजे शिव रुद्रसभिगै अयानो मृडदेवते परिणो रुद्रहेति विडक्ते परितृगायो अवस्थिरामगवद्वसनु क्वमीजसो गायति नायमिडा वेदुष्टमसि वशिवो नः सुमना भवा परं वृक्ष आयुधाय निधाय कृतिं वसान आचरं विनाक विप्रद्रागहि विक्रीद विलोहिते नमस्ते अस्तु भगवः जाते सहस्रगुंहेतयो अस्मन्निपन्तुता सहस्राणि सहस्रो भावस्तव हेतयः तासामि भगवः पराचीना मुखाग्रे असंख्यात सहस्र रे रुद्र अधिभूम्याय ते खागुं सहस्र जने वदन्वानि तन्मसि कर्णवे अंतरिक्षे भवादि ते खागुं सहस्रयो जने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः रुद्रावसिताः ते खागुं सहस्रयो जने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सवादाक्षमधराः ते खागुं सहस्रयो जने वदन्वानि तन्मसि
जराय नीलग्र्या विलोहितः ते काकुंसहस्रयोजने वदन्वानि तन्मसि ते भूतानाम् अधिपतयो विशेषादागमनः ते काकुंसहस्रयोजने वदन्वानि तन्मसि ते पतां पतिच्च ऐलकृता आयुरुदा ते काकुंसहस्रयोजने वदन्वानि तन्मसि ते तानि प्रचरन्ति हसानि गङ्गिणः ते काकुंसहस्रयोजने वदन्वानि तन्मसि ते कुं विविदन्ति पात्रे कुर्वितो जनानां ते काकुंसहस्रयोजने वदन्वानि तन्मसि एतावन्तश्च भूय जा एतावन्तश्च भूया गुंसस्तादेशो रुद्रावितस्तिरे एकापुंसहस्रयोजने वदन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे जीवे जे काम्बरकामिकवा तेभ्यो दश प्राचे दश दक्षिणा दश प्रतीचे दशोर्ध्वा तेभ्यो नमो अस्तु तेनो वृणोतेनो मृडयन्तु जे जन्दिक्मो जचनोद्दिष्टितमेकं जम्बे दद्मः नमो रुद्रेभ्यो जे अन्तरिक्षे जे वात एकवा तेभ्यो दश प्राचे दश दक्षिणा दशपते चेदसो ते चेदसोर्ध्वा तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते दिक्मो जचनोद्दिष्टितमेकं जम्बे दद्मः नमो रुद्रेभ्यो जे कामन्नमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशो दीचिर्दशोर्ध्वा तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिक्मो जचनोद्दिष्टितमेकं मेकं जम्बे दद्मः हरिः ॐ भयगं सोमव्रते तव मनस्तनोखो बिभ्रताः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्राङ्गम्बिकया गुसुस्वहे कते रुद्रभागः आकुस्ते पशो अवरुद्रमदिमः जदेवं त्र्यम्बक जतानुपस्करद्यतानः श्रेयसस्करद्यतानो व्यवसाययाता शिवे खजङ्गे स्वाय पुरुखाय वेगनं सुखं मेघाय मेघे त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनं रुवारिवन्दनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं प्रतिवेदनं उर्वारुकमिरवन्दनान् मृत्योर्मुक्षीयमामृतात् एतते रुद्रवसन्तेन पुरवजोतिः अवतत धन्वा पिनाकवसः कृतिवासः अहिगुंसन्नः शिवोतिः आयुकं जन्मगृहे कश्यपस्यत्रायुकं शिवो नामासु जदे पिता नमस्ते अस्वमाहि गंसीः निवर्तयाम्यायुखे नात्याय प्रजन्नराय यस्वोखाय सुप्रजा यस्वेर्जाय अग्ने गौहृदये नासनि गौहृदये ग्रेण पशुपतिं कृतन् हृदयेन भवन् जग्ना सर्वं यतस्नाभ्यामीशान्मन्युना महादेवमन्तः प्रसव्येन ग्रन्देवन् वनिषुन् वसिष्ठनुः सिंहिनिकोशायभ्यां माल्लोहितेन मित्रगुं सोम्रवृत्ते रुद्रन्तो प्रकटे मरोतो बलेन साध्या प्रमुद्या भवस्य कान्त्या गुं रुद्रशान्तः पार्श्व्यं महादेवकिच्छवसिष्ठानो पशुपतेः पुरे ततः हरि ओम वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसीदश्च मे धेतश्च मे क्रतुश्च मे श्लोकश्च मे श्रवश्च मे सुदिश्च मे ज्योतिश्च मे स्वरश्च मे अग्नेन वन्दामः प्राणच मे पानच मे ध्यानच मे शुचञ्च विदञ्च आदिञ्च मे वाक्यच मे मनच मे चक्षुच मे श्रोत्रञ्च मे यक्षच मे बलञ्च मे यज्ञेन गलवन्ताम् ओजश्च मे सहच म आत्मा च मे तनु च मे शर्म च मे वर्म च गानि च मे स्तीनि च मे परुगुंखी च मे शरीराणि च म आयु च जरा च मे यज्ञेन गलवन्ताम् आधिपत्यञ्च मे मनुश्च मे भामश्च मे मश्च मे धीमा च मे महिमा च मे वरिमा च मे ररिमा च मे वरिमा च मे राधिमा च मे वृद्धं च मे विधि च मे जगनेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगत् च मे धनं च मे विषं च मे महः च मे क्रीडातं मोद च मे जातं च मे जनिकमानं च मे सुप्तं च मे सुकृतं च यज्ञेन कल्पन्ताम् च मे मिदं च मे स्मं च मे नाम मे जीवाताश्च मे गाय च मे च मे मित्रं च मे भयं च मे सुखं च मे शयनं च मे सुच मे
दिनं च मे जघ्नेन कल्पन्ताम् चन्ता च मे धर्ता च मे सेम च मे दिति च मे विश्वं च मा च मे सन्वित् च मे चात्रं च मे शोच मे प्रशोच सीरं च मे लय च मे जगेन कल्पन्ताम् च मे सुनीता च मे पय च मे रसा च मे धनं च मे सं च मे मया च मे प्रियं च मे नूकामाश्च मे कामाश्च मे सोमनाश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेया च मे वसिया च मे यदसा च मे जगेन कल्पन्ताम् ओर च मे सुनता च मे पय च मे रस च मे धितं च मे मग्धो च मे सग्धि च मे सपीत च कृष्ण च मे वृष्टि च मे जैत्रं च म औतिभद्यं च मे जगेन कल्पन्ताम् वैश्च मे रया च मे पुष्टं च मे पुष्टि च मे विभू च मे प्रभु च मे पूर्णतरं च मे पुरयं कुव्यं च मे शीतं च मे तं च मे चुचु च मे वेतं च मे वेदं च मे भक्तं च मे भक्ष मे सुग्धं च मे सुपत्यं च रिद्धं च मे रिद्धि च मे कृतं च मे कृति च मे मति च मे सुमति च मे जगेन कल्पन्ताम् वैवा च मे दशवा च मे मासा च मे तीला च मे मुकुरा च मे खलवा च मे प्रियंगा च मे रण्या च मे श्यामाका च मे नीलारा च मे गोधूमा च मे मसूरा च मे जगनेन कल्पन्ताम् अस्मा च मे मृतिका च मे गृह च मे पर्वता च मे सिकिता च मे वनस्पतय च मे हिरण्य च मे यश च मे श्यामं च लोहं च मे सी च मे त्रपु च मे जगेलन्ताम् अग्नि च मे आप च मे विरुधय च मे औषधय च मे कृपया च मे कृपया च मे ग्राम्या च मे बसवाश्च मे अरण्या च मे भीतं च मे भीतिश्च मे भूतं च मे भूतिश्च मे जगनेन कल्पन्ताम् वशु च मे वसति च मे कर्म च मे शक्ति च मे अर्थ च म एम च मे इत्या च मे गति च जगेन कल्पन्ताम् अग्नि च म इन्द्र च मे सोम च म इन्द्र च मे सविता च म इन्द्र च मे सरस्वती च म ओघा च म इन्द्र च मे बृहस्पति च म इन्द्र च मे जगनेन कल्पन्ताम् पृथ्वी च म इन्द्र च मे अन्तरिक्षं च म इन्द्र च मे दो च म इन्द्र च समा च म इन्द्र च मे नक्षत्राणि च म इन्द्र च मे दिश च मे इन्द्र च जगेन कल्पन्ताम् च म इन्द्र च मे अन्तरिक्ष च म इन्द्र च मे च म इन्द्र च मे साम च म इन्द्र च मे नक्षत्राणि च म इन्द्र च मे धीता च म जगेन कल्पन्ताम् आग्रण्या वैश्वदेव च मे ध्रुवा च मे वैश्वानर च म इन्द्राग्न च महावैश्वदेव च मे मरुतिया च मे निष्केवल च मे सावित्र च सारुस्त च मे पात्नीवतयोज च मे हरियोजन च मे जगेन कल्पन्ताम् आग्रण्यं च मे स्त्रु च मे समा च मे वायव्यानि द्रोणकल च मे द्राव च मे दिशवते च मे भूतवृ च मे आधवनीय च मे वृख च मे भृतश्च मे स्वगाकार च मे जगेन कल्पन्ताम् च मे घर्म च मे कच्च मे सूर्य च मे प्राण च मे च मे दिनं च मे पृथ्वी च मे दीच च मे ऋक् च मे द्यो च मे गुले सकरो च मे दिनं च मे जगेन कल्पन्ताम् व्रतं च मे ऋतवद च मे तपश्च मे संवत्सर च मे अहोरात्रे दुष्टवी च मे जगनेन कल्पन्ताम् एका च मे एका च मे त्रि च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च मे एकविंशति च मे एकविंशति च मे त्रयोविंशति च मे त्रयोविंशति च पञ्चविंशति च मे पंचविंशति च मे सप्तविंशति च मे सप्तविंशति च मे नवविंशति च म एकत्रिविंशति च म एकत्रिविंशति च त्रयस्त्रिविंशति च मे जगेन कल्पन्ताम् ष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशति च मे विंशति च मे चतुर्विंशति च मे चतुर्विंशति च मे अष्टाविंशति च मे अष्टाविंशति च मे दात्रिविंशति च मे दात्रिविंशति च मे खट्रिविंशति च खट्रिविंशति च मे चत्वारिविंशति च मे चत्वारिविंशति च मे चतुर्चत्वारिविंशति च मे
चत्वारि गुंसुष्टमे जगेन गगनवन्तां च मे त्रिवेच मे द्वितीयावाच मे द्वितीयो हि च मे पञ्चाविच मे पञ्चाविच मे त्रिवदा च मे त्रियावाच मे चोहि च मे अग्नेन कल्पन्ताम् पश्वाट च मे पष्टो च म उक्षा च मे वासा च मे ऋषभय च मे वृ च मे नड्वा च मे धेनु च मे जगेन गलवन्तां वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा पतये स्वाहा मुक्ताय स्वाहा मुक्तवे नगुंसिनाय स्वाहा विनगुंसिनाय अन्त्याननाय स्वाहा अन्त्यभुवनाय स्वाहा भुवनस्य पतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा शेर्जमाने ऊर्जे त्वाभिष्टाये त्वा प्रजानां त्वाधिपत्याय आयुर्जज्ञेन गलवन्तं प्राणो जज्ञेन गलवन्तां चक्षुर्जज्ञेन गलवतां होत्रं यज्ञेन गलवतं वाक्यज्ञेन गलवतां मनोजज्ञेन गलवतां आत्मा जज्ञेन गलवतां ब्रह्मा जज्ञेन ज्योतिर्जज्ञेन गलवतां सर्वज्ञेन गलवतां पृष्ठं जज्ञेन गलवतां चक्षो जज्ञेन गलवतां स्तोमच्चारि गुच्चारि कच्चा सामच्च बृहरतन्तरञ्च स्वरदेव आगन्मामृत अभूम प्रजापते प्रजा अभूमवेत् स्वाहा ॐ मारिचं वाचं प्रपदे मनो जजो प्रपदे साम प्राण प्रपद चक्षो श्रोत्रं प्रपदे भागो जः सौजो मयि प्राणपान् जन्मे छिद्रं चक्षुषो हृदय समनसो वाति तृणं बृहस्पतिर्मे दद्यात् सन्नो भुवनता सन्नो भवतो भुवनस्य जस्पति भूर्भुवः स्वाहा ओम कया नचित्र आभुवधोति सदा वृतः सका कया षष्ठया वृता तस्ता सत्यो मदानगुं इष्टो मन्सन्दसः दिटादिजावसे वसुः अविखुण सगानां वेत्रिणां सतं भवसयोतिभिः कया तन्नौत्याभिप्रमन्दसे विष्णुकया स्तोतिभ्य आव स इन्द्रो विशति राजते सन्नो स्तुतिपदे सञ्जतुजते सन्नो मित्र संवरुणः सन्नो भर्तुर्जमा सन्न इन्द्रो जते सन्नो विष्णुरुक्रमा सन्नो वाता पवतः सन्नस्तः पदसूर्यः सन्नः कनिग्रहदेव पर्जन्यो अविवर्गतो आनिशं भवन्तु न सकुङ्रात्रिः प्रतिधीय मा सन्न इन्द्रामवतामवो वे सन्न इन्द्रावरुणा राताभ्य सन्द्रयि खडा भूधरा वाजसातो समृद्धा शोभिता सञ्जो सन्नो देवी रविष्टे आपो भवन्तु पीतये सञ्जो रविस्रवन्तु न स्योनावृतिनो भव क्षरा निवेशनी जक्षान सर्वदा आपो इष्टामयो स्थान ऊर्जेतये महिरणाय चक्षसे जो वः शिवतमो रसभाजयते हरावसतिरिवमात् तस्मा अरङ्गवो वचयाक्षजिन्वता आपो जनेता च नः ॐ द्योः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिर्जे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि हरे ओम स्वस्तेन इन्द्रो धृते त्रिगुङ्गमामद्रजा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्य हंसमुक्षानि सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहि धृते त्रिगुङ्गमाच्योक्ते सन्दृशि जन् व्यासञ्चोक्ते सन्दृशि व्यासम्म नमस्ते हरसे गो नमस्ते अस्वचिके अन्यास्ते अस्मन्तपन्तु हेतयः पावको अस्माभ्यः गुंसिवो भवा नमस्ते असो विद्युत्ते नमस्ते स्तनैत्नवे नमः स्वमीहसे जतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् अप ओखदयाः सन्तु दुर्मियास्तस्मै सन्तु जोस्माद्वेष्टि चन्वयन्तिक्माः चक्षुर्देवहितं पुरसात शुक्रमुच्चारत पश्येम सरदाः सतं जीवेम सरदाः शतगुं शृणुयाम सरदाः शतं प्रभवाम सरदा शतमदीनाः स्याम सरदाः शतं भूयश्च सरदाः शतात हरि ओम स्वस्तिनो वेदश्रवाः स्वस्तिनः भोगा विश्ववेदाः स्वस्तिनस्तार्क्ष्यो हरिश्चरेणे स्वस्तिनो बृहस्पतिर्दधातु
पयः पृथिव्यां पयः गरीषोपयो दिव्यन्तरिक्षे पयोधा पयोवती प्रदिशा सन्दुमयं विष्णोरराटमसि विष्णोः सनस्तेस्तो विष्णु शूरसि विष्णो ध्रुवोऽसि वैष्णवसि विष्णवे त्वा अग्रदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता हल्या देवता भरतो देवता विश्वे देवता देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता हरि ओम सद्यो जात प्रपद्यामि सद्यो जाताय वे नमो नमः भवे भवे नाति भवे भवस्य मां भवोद्भवाय नमः वामदेवाय नमो श्रेष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकटाय नमो बलविकटाय नमो बलाय नमो बलप्रदाय नमः सर्वभूतमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो अस्तु मे अस्तु रुद्रेभ्यः तदपुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशान सर्वमिद्यानम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा असु सदा शिवो मा शिवो नामासुजते पिता नमः असु माहि वंशेः निवर्तय युखे नाद्याय प्रजन्मराय शोखाय सुप्रदास्ताय सुवीर्याय स्वानि देवदूतानि प्रणस्वाय तन्न आस्वाहा ॐ द्योः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्ति ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि हरिः ॐ मा सर्वेकां वे नमत्वेदानां गुङ्रसेना विषिञ्चति हरिः ॐ यदक्षरपदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवा प्रसीदा परमेश्वरा ओम अनेना कृतेन श्री रुद्राभिषेकर्माणा श्री भवानी शंकर महारुद्रा प्रियंताम नमः। लेफ्ट हैंड से बंद करके राइट हैंड से बंद करके छोड़ दीजिए। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम्